नमस्कार आपल्या सगळ्यांचे संस्कृतीचे यूट्यूब चॅनलमध्ये स्वागत आहे आज आपण श्रीमद् भगवद्गीतेच्या दुसऱ्या अध्यायामधील पुढील श्लोक बघणार आहोत ना सतो विद्यते भावो ना भावो विद्यते सत उभा दृष्टवयस्तर्शि अविनाशी तु येन सर्वमिदं ततम विनाशमव्यया न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत य एनं वेत्ति हन्तारै यश्चैनन्मन्यते हतम् उभौ तौ न विजानी हन्ति न हन्यते न जायते म्रियते वा कदाचि नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदविनाशिन नित्यं य एनमजमव्ययं कथं स पुरुष पार्थकं घातयति हन्तिकम् सांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनै छिन्दन्ति शस्त्राणि नैनै दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः छेद्यो यमधा यो यमक्लेो शोष्य चित्यसर्वगतस्थाणू रचलो यम सनात रचलो यम सनातनहा अधिक व्हिडिओ बघण्यासाठी चॅनलला लाईक शेअर आणि सबस्क्राईब करा आणि आपल्या माहिती इतरांना देखील पाठवा